రాధేకృష్ణ. ఓం శ్రీ గురుభ్యో నమః. శ్రీమన్నారాయణీయం దశకం నంబర్ 91. భక్తి మహత్వం. ట్యూన్ సాంద్ర 1. శ్రీకృష్ణత్వత్పదోపాసనం అభయతమం బద్ధమిథ్యార్థదృష్టేః మర్త్యస్యార్థస్య మన్యే వ్యపసరతి భయం येन सर्वात्मनैव यत्तावत्त्वत्प्रणीतानि भजनविधीन् आस्थितो मोहमार्गे धावन्नभ्यावृताक्षः स्खलति न गुहचित् देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत्कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि जात्यापीह श्वपाकस्त्वयि निहितमनः कर्म वागिन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनास्त्वत्पदाद्विप्रवर्यः भीतिर्नाम द्वितीयाद् भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याप्यासशीलो हृदयमिह यथाशक्ति बुद्ध्या निरुन्ध्यां माया विद्धेतु तस्मिन् पुनरपि न तथा भाति मायातिनाथं तं त्वां भक्त्या महत्या सततमनुभजन् ईशभीतिं विजह्याम् भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाध्ये पुण्यभाजां श्रियैव जगति श्रीमतां सङ्गमेन तत्सङ्गो देवभूयान् मम खलु सततं तन्मुखादुन्मिषद्भिः त्वन्माहात्म्यप्रकारैर्भवति च सुदृढा भक्तिरुद्धूतपापाम् श्रेयो मार्गेषु भक्तौ अधिकबहुमतिर्जन्मकर्माणि भूयो गायन् क्षेमाणि नामान्यपि ततु भयतः प्रतृतं प्रतृतात्मा उद्यद्धासः कदाचित् कुहचिदपि भृतन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रणुन्त्यन् अयि कुरु करुणां लोकबाह्यश्चरेयम् भूतान्येतानि भूतात्मकम् अपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रून् अपि यमितमतस्त्वन्मया ध्यानमानि त्वत्सेवायां हि सिद्ध्येत् मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधो अपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् क्षुद्रुडार्यैः भवसरणिभवैस्त्वन्निलीनाशयत्वात् चिन्ता साधत्यशाली निमिषलवमपि त्वत्पदात् अप्रकम्पः इष्टानिष्टेषु तुष्टि व्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्त्वन्नकेनोत् अधिकशिशिरितेन आत्मना सञ्चरेयम् भूतेष्वेषु त्वदैक्य स्मृतिसमधिगतो नातिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपां त्विक्षु भूयादुपेक्षाम् अर्चायां वा समर्चा कुतुकमुरुतर श्रद्धया वर्धतां मे त्वत्संसेवी तदापि धृतमुपलपते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुतात् आत्मना विक्षिपन्ति
जीवान् भूयिष्ठकर्मावलिविवशगतीन् दुःखजाले क्षिपन्ति त्वन्मायामाभिभून्माम् अयि भुवनपते कल्पते त्वत्प्रशान्त्यै त्वत्पादे भक्तिरेवेति यवददयि विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्तुष्बलमुदितविवेकोऽहम् आचार्यवर्याः लब्ध्वा त्वत्रूपतत्त्वं गुणचरितगदाद्युद्भवद्भक्तिभूमान् मायामेनां धरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायं पूर्वरङ्गः पवनपुरपते नाशया शेषरोगान् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द राधे कृष्ण।